नारायणं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुष्टाभिभोगवे ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमोमलः यत्पत्रा पुण्डरीकाक्षं तवेलक्ष्मै नरस्तः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं व्यापरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययर्पितः यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिन् जागरयं याङ्गी पुनरेवायुगक्षये तस्य लोकाप्रदानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिविकैतीतानि तानि वक्ष्यामि बोधये विष्णो नाम सहस्रस्य वेदव्यासो महान् ऋषिः छन्दोनुष्टं तदा देवो भगवान् देवकीस्तः अमृतां शुष्को बीजं शक्तिर्देवकी नन्दनः त्रिसामावलयं तस्य शान्तत्ते विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकारूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धभोगानु इति बीजं देवकी नन्दना स्पष्टेति शक्तिः उद्भवा शोभनो देव इति परमो मन्त्रः शङ्खपुर्नन्दती चक्रेति कीलकं शारङ्गदण्डा गदाधर इत्यस्त्रं रथाङ्गापाणि रक्षोभ्य इति नेत्रं त्रिसामासामकस्सामेति कवचम् आनन्दं परब्रह्मेति योनिति ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुकैङ्कर्यरूपे श्रीसहस्रनामजपे विनियोगः चित्रं ब्रह्मव्यतेदं त्रिभुवनपुरुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगीरुद्यानगम्यं वन्दे विष्णुं पावयहरं सर्वलोकैकनाथं वेदश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोपासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं शक्तिकुण्डलं सतीकवस्त्रं सरसीभूषणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् अमृत्युः सर्वदुःखसिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मञ्जनशास्त्रा विश्रुतात्मा स्फुरारिः गुरुर्गुरुर्ब्रह्मो धाम सत्या सत्या परात्मानमेवीनिहा शौरी शूरशूरजनेश्वरः मातिलोकेशा केशवा केशिवा हरिः कामदेवा कामपाला कामी कान्ता कृतागमः अनिर्देशवपुर्विष्णो वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणा प्रियः महाब्रह्मो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्ञो महायज्ञो महाकविः सव्यसवप्रियस्तोत्रं सुरस्तोत्रारणप्रियः पूर्णाभ्रैधा पुण्या पुण्यकीर्तिरनामयः मनोजवास्तीर्थकरो वसुवेगा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसु महाहरिः सत्कति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासासु यामनः भूतासो वासुदेवा सर्वासु निलयो नरः तत्पदा तत्पदो दुःखो दुर्करो दापराधिनः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकामूर्तिरव्यक्ताचलमूर्ति शताननः एकोनैकान्तमन्त्रं किं यत्तत्परमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णावर्णो हेमाङ्गो वराङ्गा चन्दनाङ्गरी वीराः विषमाशूर्यो कृताशीरतनक्षरः अमानी माधवो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा वेदलोदन्या सत्यमेधा धराधरः तेजो
चतुर्भुजाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्योगा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदा विवेकः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गा सुतन्तु तन्तुवर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दर सुन्दो रत्ननाभा सुलोचनः आर्कोपासजनसृष्टि जयन्ता सर्वविजयी सुवर्णा बिन्दुरक्षोभ्यः पावनोदिनः अमृतांशो अमृतबहु सर्वज्ञो सर्वतोमुखः सुरः सुव्रता सिद्धा शत्रुभिर्शत्रुतावनः नद्योदो दुर्बलो चत्वाराणोराम्रानिचोदनः सहस्राक्षी सप्तजूहा सप्तैका सप्तवामनः अमूर्तिजनकोचित्यो भयकृद्भयनाशनः अनुद्भुतस्तूलो गुणद्धो निर्गुणो मः आतृता स्वातृता स्वास्वा ब्रह्मंशो वंशमर्दनः बालकृत्कलितो योगी योगीशा सर्वकामदः आश्रमाश्रमनक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैकादमः अपराजिता सर्वसपो नियन्ता नियमो यमः सत्त्ववान् सात्विका सत्या सत्यधर्मा परायणः अभिप्राया प्रियरोहा प्रियकृत्प्रीतिवर्धनः विहाय सहति ज्योति सुरुचिर्भूतविभ्युः रविर्विलोचनः सूर्या सविता रविलोचनः अनन्तामुदोद्भोक्ता सुपदो नैकतो गजः अनिर्विन्यासतामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कविरा कविरव्ययः स्वस्तिदा स्वस्ति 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 दक्षिणः अरौद्रौ कुण्डले चक्रे विक्रम्योधिरशासनः शब्दाधिका शब्दसः शिशिरा शर्वरीकरः अक्रूरापेक्षरो दक्षो दक्षिणां शमिनाम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः प्रियाः रक्षणं सन्तो जीवनं पर्यवस्थितः अनन्तारूपोऽनन्तश्रीकितमन्युर्भयापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिपूर्वो लक्ष्मी सुविरो रुचिराङ्गदः